So chant this Om chanting at least 21 times, or you can keep it up to half an hour. You will be peaceful. God bless you. Thank you. Harihi Om Tat Sat. Shri Ganeshaya Namaha. Shri Saraswatyai Namaha. Shri Gurubhyo Namaha. Harihi Om. Now I will chant Mandukya Upanishad. Mandukya Upanishad is about Om, Omkara. And how to make Om sadhana, it is described in Dhyana Bindu Upanishad. But here, what Om is and how it functions in individual life and in the universe, it is written in the Mandukya Upanishads. So Mandukya Upanishad is the authority for Om sadhana, Omkar Diksha. And Adi Guru Bhagavan Shankaracharya made bhashya on it, and not only bhashya on it, also his great Guru Gaudapadacharya wrote Mandukya Karika, and there are 4 chapters in that. Agam Prakarana means the knowledge chapter. Vaitatya Prakarana means the Maya chapter or illusion chapter. Advaita Prakarana means non-dualisms chapter. And Alat Shanti Prakarana means by the illusion what round way our mind goes and life goes, that becomes a stop of this chakra, of this sansara. That is Alat Shanti Prakarana. This is a very big scripture, but if you just listen the sound vibration is so powerful that you will get higher inspiration and peace in mind, divinity in your actions. So please listen the Mandukya Upanishad sound. Harihi Om. Bhadram karnebhi shrunuyama devaha. Bhadram pashyemakshavirjajatraha. Sthirairangaistuštuvaggung sastanubihi. Vyashema deva hitanjadayuhu. Om swasti na indro vriddhashravaha. Swasti na pukha Vishwavedaha. Swasti nastaksho arishtanemihi. Swasti no brihaspatir dadhatu. Om Shanti Shanti Shanti. Om Ityada
एतदक्षरमिदग्गुं सर्वं तस्योपव्याख्यानभूतं भवद्भविष्यदिति सर्वमोङ्कार एव यच्चान्यत्रिकालातीतं तदप्योङ्कार एव सर्वगुं ह्येय ब्रह्मायमात्मा ब्रह्म सोऽयमात्मा चतुष्पात् जागरितस्थानो बहिःप्रज्ञः सप्ताङ्ग एकोनविंशतिमुखः स्थूलभुग्वैश्वानरः प्रथमः पादः स्वप्नस्थानो अन्तःप्रज्ञः सप्ताङ्ग एकोनविंशतिमुखः प्रविभुक्तभुक् तैजसो द्वितीयः पादः यत्र सुप्तो न कञ्चन कामं कामयते न कञ्चन स्वप्नं पश्यति तत्सुषुप्तं सुषुप्तस्थान एकीभूतः प्रज्ञानघन एवानन्दमयो ह्यानन्दभुक् चेतोमुखः प्राज्ञस्तृतीयः पादः एष सर्वेश्वर एष सर्वज्ञ एष अन्तर्यामी एष योनिः सर्वस्य प्रभवाप्यौ हि भूतानां नान्तः प्रज्ञं न बहिःप्रज्ञं नोभयतः प्रज्ञं न प्रज्ञानघनं न प्रज्ञं न प्राज्ञम् अदृष्टमव्यवहार्यमग्राह्यमलक्षणमचिन्त्यमभ्यपदेश्यमेकात्मप्रत्ययसारं प्रपञ्चोपशमं शान्तं शिवम् अद्वैतं चतुर्थं मन्यन्ते स आत्मा सोऽविज्ञेयः सोऽयमात्माध्यक्षरमोङ्कारोऽधिमात्रं पादामात्रा मात्राश्च पादा अकार उकारो मकार इति जागरितस्थानो वैश्वानरोकारः प्रथमा मात्राप्तेरादिमत्वाद्वा आप्नोति ह वै सर्वान् कामानादिश्च भवति य एवं वेद स्वप्नस्थानस्तैजस उकारो द्वितीया मात्रोत्कर्षादुभयत्वाद्वोत्कर्षति ह वै ज्ञानसन्ततिं समानश्च भवति नास्या ब्रह्मवित्कुले भवति य एवं वेद सुषुप्तस्थानः प्राज्ञो मकारस्तृतीया मात्रा मितेरपीतेर्वा मिनोति हवा इदं सर्वम् अपीतिश्च भवति य एवं वेद अमात्रश्चतुर्थो अव्यवहार्यः प्रपञ्चोपशमः शिवोऽद्वैतः सर्व एव ओङ्कारमात्मैव संविशत्यात्मानं य एवं वेद य एवं वेद ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवाग्गुंसस्तनूभिः व्यशेम देवहितं जदायुः ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः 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 सुशान्तिर्भवतु सर्वारिष्टप्रशान्तिर्भवतु।